यज्ञ नारायण भगवान की जय। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वजः मंगलम पुंडरीकाक्ष मंगलाय तनो हरि मंगलम भगवान शंभो मंगलम वृषभध्वजः मंगलम पार्वतीनाथ सर्वमंगलमंगलम् सर्वमंगलमंगलम् अथ पवित्रीकरणम्। ॐ अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वः यः स्मरेत् पुण्डरीकाक्षं सवाह्याभ्यन्तरः शुचिः। ॐ पुण्डरीकाक्षः पुनातु मां पुण्डरीकाक्षः दिराचमनम्। ॐ केशवाय नमः। केशवः पुनातुः। ॐ नारायणाय नमः। नारायणः पुनातुः। ॐ माधवाय नमः। माधवः पुनातुः। हस्तौ वृक्षाल्या ऋषिकेशाय नमः। आसनशुद्धिः। ॐ पृथिवीति मन्त्रस्य मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आसनपवित्रकरणे विनियोगः। ॐ पृथिवी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवीं पवित्रं कुरु चासनम्। अथ पवित्रीधारणम्। ॐ पवित्रैस्तौ वैष्णव्यो शालिदुर्वः प्रशवौर्गुणा नक्षत्रेण पवित्रेण सूर्यस्य तस्या देवाविदरपते पवित्रभूतस्य गामः पुने रक्षके अम्मा यजमानस्य भालेन भद्रतिलकाकृतिः। ॐ आदित्याः वशवो रुद्रा विश्वे देवा मरुद्गणाः तिलकं तु प्रयच्छन्तु धर्मकामार्थसिद्धये इष्टकामार्थसिद्धये पूजाकामार्थसिद्धये। हस्तौ वृक्षाल्या शिखास्पर्शः छिद्रूपिणीमहामाये दिव्यतेजः समन्विते तिष्ठदेवी शिखा मध्ये तेजो वृद्धिं कुरुष्व मे। तेजो वृद्धिं कुरुष्व मे। अथ प्राणायामं कुर्युः। ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ आपो ज्योतिरसोमृतं ब्रह्मभूरभुवः स्वरोम्। हस्तौ वृक्षाल्या हस्ते पुष्पाण्यादाय गुरुं ध्यायेत विष्णुं ध्यायेत। At first, before the entering the today yajna procedure, worshipping and puja, at first we are going to memorize to the lotus feet of Lord Vishnu, the God of all kind of worshipping and spiritual ritual works, and our dearest Gurudeva, on whose lotus feet we have our devotions, we have our dedications, we have our faith. Is like Gurudeva, we are going to dedicate our attention to the lotus feet of Lord Vishnu and Lord Gurudeva at first. Okay? Lord Vishnu and Gurudeva
Yeah. Guru, our master, our life master. Yeah. Yeah. Hari Om. Om Santakaram Bhujagashayanam Padmanabham Suresham Vishwadharam Gaganasadarsam Meghavarnam Subhangam Lakshmikantam Kamalanayanam Yogavidhyanagamyam Vande Vishnum Bhavabhayaharam Sarvalokaikanatham गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वराय गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः श्री विष्णवे नमः श्री गुरुचरणकमलेभ्यो नमः।